विध बुद्धिः प्रेरयति सर्वाणि इन्द्रियाणि प्रवर्तयति तस्य परमात्मनः श्रेष्ठं तेजः ध्यायन्तः शास्त्र विषये वयम् ईश्वर अनुमानम् एवं कृतवन्तः। एवं शक्ति सादृश्ययोः अतिरिक्त पदार्थत्वम् अस्ति वा न वा इति चिन्तनं कृतवन्तः। शक्तिः अतिरिक्त पदार्थः इति केचन शक्तिः अतिरिक्त पदार्थः न भवति इति केचन एवमेव सादृश्यमपि अतिरिक्त पदार्थः न भवति इति अत्र केऽपि सन्देहाः सन्ति वा वत्से? न सन्ति महोदय। शिवकुमार महोदय संदेशः सन्ति वा? संदेहः वा सन्देशः? महोदय हाँ न महोदय न सन्ति न सन्ति महोदय सन्देहाः न सन्ति। लास्ये भवत्याः न सन्ति महोदय। किं लिखित किम् उक्तमिति दशवाक्येषु लिखतु इत्युक्तं लिखितं वा? आं महोदय लिखितं। लेखितुं शक्तं वा? पञ्चवाक्यानि लेखितुं शक्तं वा न वा? शक्तमेव महोदय। अत्र ईश्वरानुमानस्य विषये लिखितं मया। लिखितवती वा? आं महोदय ईश्वरानुमानस्य विषये लिखितं। लिखितवती वा? आम् आं महोदय लिखितवती। लिखितवती पठतु। तर्हि पठति वा? पठति चेत् पठतु। यत् सावयवं वस्तु तदुत्पन्नं वस्तु इतः पूर्वं तदिदानीम् अस्ति इति कार्यम् उच्यते। प्रागभावप्रतियोगि कार्यं यस्य उत्पत्तिः तस्य प्रागभावः इति कार्यस्य विषये श्रुत्यङ्कुरादयः कार्याणि सर्वेषां कार्याणां कर्ता भवेत्। ततः श्रुत्यङ्कुरादिकं कर्तृजन्यं। कर्तुः कार्यस्य ज्ञानम् इच्छा प्रयत्नः सन्ति। ज्ञानेच्छा प्रयत्नवान् पुरुषः कर्ता। सृष्टेः ज्ञानं भवेत्, कर्तुम् इच्छा भवेत्। चिकीर्षा क्षित्यङ्कुरादिकं कर्तृजन्यम् इति प्रतिज्ञावाक्यं भवति। कार्यत्वात् हेतुः यत्र यत्र कर्तृत्वं तत्र तत्र कर्तृजन्यत्वं यथा घटविषये कर्तृत्वं कुलाले अस्ति, कार्यत्वं घटे अस्ति। अभवद् वा? आं महोदय अभवत्। इतोपि लिखितवती वा? न समाप्तं महोदय।
अत्र शरीराजन्यत्वादि विषयं न लिखितवती पुनः पूर्वपक्षं न लिखितवती आम् तदपि लिखतु आम् लिखामि नित्यं गुरादिकं कर्तृजन्यं कार्यत्वात् घटवत् यत्र यत्र कर्तृजन्यत्वं तत्र तत्र यत्र यत्र कार्यत्वं तत्र तत्र कर्तृजन्यत्वं यथा घटादिकं घटादिरूपं कार्यं कुलालरूपकर्तृजन्यं भवत्येव अतः कार्यत्वम् अस्ति तर्हि कर्तृजन्यत्वं स च कर्ता क्षित्यङ्कुरात्वादिति स्वशरीर उपयोगमपि करोति अतः शरीरजन्यत्वम् अस्ति तर्हि एव कर्तृजन्यत्वं भवति शरीरजन्यत्वं नास्ति इति कृत्वा ईश्वरः जगत्सृष्ट्यर्थं क्षित्यङ्कुरादि सृष्ट्यर्थं ईश्वरस्य शरीर स्पर्शादिकं वा शरीर चेष्टादिकं वा अस्माभिर्न दृश्यते सर्वत्र कार्येषु सर्वत्र बहुषु कार्येषु अस्माभिः अक्रियमाणेषु कार्येषु ईश्वरस्य कर्तृत्वं वर्तते इति वयं जानीमः किन्तु तत्र शरीरजन्यत्वं न दृश्यते अतः शरीराजन्यत्वात् कर्तृजन्यत्वं साधयामि तथा च कार्यत्वरूपहेतुः सत्प्रतिपक्षदोषभूयिष्ठः भवति इति पूर्वपक्षः समाधानं वयं कुर्मः वयं बहुत्र दृष्टवन्तः यत्र यत्र कार्यत्वं तत्र कर्तृजन्यत्वम् इत्येव किन्तु शरीराजन्यत्वं नास्ति चेदपि कर्तृजन्यत्वं सर्वैरपि अङ्गीक्रियते यतः योगी एकं भवननिर्माणं करोति अथवा कश्चन महानुभावः मम आगमनाभ्यन्तरे एवं भवनं कर्तव्यम् इति कैरपि पृष्टस्य प्रश्नस्य समाधानं वदति सः योगी तथा च कर्तृजन्यत्वं नास्ति तत्र सः योगी भवनम् इति वदन्ति अथवा तस्य यजमानस्य भवनम् इति वदन्ति तत्र सर्वत्रापि शरीरजन्यत्वम् इति नास्ति अतः शरीराजन्यत्वं नास्ति इति क्षित्यङ्कुरादिकं कर्तृजन्यं क्षित्यङ्कुरादिकं कर्तृजन्यं शरीर अजन्यत्वात् इति एवं शरीराजन्यत्वेन कर्तृजन्यत्वं शरीराजन्यत्वेन कर्तृ अजन्यत्वं साधयामः इत्युक्ते एवं न भवति इति पूर्वपक्षिणः समाधानं वयं कृतवन्तः अतः क्षित्यङ्कुरादिकं
कार्यमिति कृत्वा कर्तृजन्यत्वं सिद्ध्यत्येव इति अस्माकं पूर्वपक्षस्य समाधानम्। ईश्वरः विनापि कर्तारम् ईश्वरः विनापि शरीरप्रयोगं संकल्पेन जगतः निर्माणं करोति। अतः शरीर अजन्यत्वेपि कर्तृजन्यत्वम् अस्ति। यथा सामान्य यजमानः शरीर अजन्यत्वेपि तस्य कर्तृजन्यत्वं दर्शयति। तस्यैव कर्तृत्वं सर्वेपि अङ्गीकुर्वन्ति। एषः कर्ता न इति केऽपि न चिन्तयन्ति। अतः शरीरचेष्टा नास्ति चेदपि कर्तृजन्यत्वं भवति इति कृत्वा नित्यङ्कुरादिकं कर्तृजन्यं कार्यत्वादिति नित्यङ्कुरादिकं कर्तृजन्यमेव इति अत्र साध्यते। एवं नित्यङ्कुरादिकं कर्तृजन्यं शरीर चुम्बनं किमर्थं कर्तृ क्षित्यङ्कुरादिकं कर्तृजन्यं शरीरजन्यत्व अभावेपि कर्तृजन्यत्वं क्षित्यङ्कुरादिकस्य सिद्ध्यति इति वयम् एवं साधितवन्तः। तदनन्तरं द्यावा पृथ्वी जनयन् देव एकः विश्वस्य कर्ता भुवनस्य गोप्ता इत्यादि कार्यकारणं तत्र भवति। शरीराजन्यत्व हेतुः अस्तु तथापि कर्तृजन्यत्वं मास्तु कर्तृजन्यत्वमेव अङ्गीकुर्मः इत्यपि वयं निरूपितम्। अस्माकं यत्र यत्र कार्यत्वं तत्र तत्र कर्तृजन्यत्वम् इति वर्तते एव। अतः तथैव वक्तव्यम् अन्यथा न वक्तव्यम् इति वयं सूचितवन्तः। एवं पदार्थानां विषये पदार्थाः सप्तपदार्थ। एतावत्पर्यन्तं पुनः केऽपि सन्देहाः सन्ति वा? अवगतं वा? अवगतं महोदय। एतदपि पूर्णं कर्तव्यम्। अनन्तरं पदार्थाः सप्त कीर्तिताः इति पदार्थाः निरूपिताः। द्रव्यगुणः तथा कर्म सामान्यं सविशेषकं समवायस्तथा भावः पदार्थाः सप्तकीर्तिताः इति सप्तपदार्थानां लक्षणम् उक्तम्। सप्तपदार्थानां लक्षणं किमुक्तं? ज्ञेयत्वं वाच्यत्वम्। अतः सर्वत्र ज्ञेयत्वं वर्तते, वाच्यत्वं वर्तते। लक्षणं किं करोति इत्युक्ते अहम् उक्तवान् इतरभेदं साधयति। यथा घटस्य यथा इतरेभ्यः भेदं साधयति। इतरभेद साधकत्वं लक्षणस्य लक्षणं।
लक्ष्यवृत्तित्वं लक्षणस्य लक्षणम् अथवा इतरभेदसाधकत्वं लक्षणस्य लक्षणम्। यथा यथा घटः घटस्य लक्षणं कम्बुग्रीवादिमत्। यत्र यत्र कम्बुग्रीवादिमत्तं तत्र तत्र घटत्वम्। घटः घटेतर भिन्नः घटेतर पटादि भिन्नः कम्बुग्रीवादिमत् पदार्थत्वात्। कम्बुग्रीवादिमत्वम् अन्येषां नास्ति, घटस्यैव भवति। पृथिव्याः लक्षणं गन्धवत्वं। गन्धवत्वं किं करोति? पृथिवी इतर भिन्ना, पृथिवी इतर श्वेतर जलादि भिन्ना, पृथिवी इतर भिन्ना गन्धवत्वात्। श्वेतर भेदवती, पृथिवी इतर भिन्ना गन्धवत्वात्। यत्र यत्र श्वेतर यत्र यत्र गन्धवत्वं तत्र तत्र इतर भिन्नत्वं। यथा इति उदाहरणं नास्ति, अतः तत्र व्यतिरेक उदाहरणं लभ्यते। इतरत् नाम जलादिकं। जलादिभेदः पृथिव्याम् अस्ति, तदभावः जलादिभेदाभावः जलादित्वं जलत्व तेजस्त्व इत्यादि धर्मः, अथवा स्नेहवत्वं उष्णस्पर्शवत्वं शीतस्पर्शवत्वं इत्यादि लक्षणानि, तानि लक्षणानि पृथिव्यां न सन्ति इति कृत्वा इतरभेदाभावत्वं वर्तते, तत्र गन्धवत्वं न वर्तते। इतरभेदाभावः अस्ति, साध्याभावः अस्ति, हेत्वभावोऽपि अस्ति। तस्य उदाहरणं जलादिकम् उदाहरणमपि अस्ति। तद्वत् पदार्थानां लक्षणं किम् इत्युक्ते ज्ञेयत्वं वाच्यत्वं ज्ञानविषयत्वं। सर्वेपि पदार्थाः ज्ञायन्ते ज्ञानविषयाः, सर्वेपि पदार्थाः उच्यन्ते वाच्याः। शब्दजन्य ज्ञानविषयाः वाच्याः इत्युक्ते शब्दजन्य ज्ञानविषयाः। शब्देन यत् ज्ञानं भवति तज्ज्ञानस्य विषयाः भवन्ति एते सर्वे, अतः ज्ञेयाः वाच्याः। वाच्याः इत्युक्ते शब्दजन्य ज्ञानविषयाः। वाच्यत्वं शब्दजन्य ज्ञानविषयत्वं। शब्दादर्थज्ञानं भवति इति कृत्वा शब्दादर्थज्ञानं भवति इति शब्दजन्य ज्ञानम् अर्थज्ञानम्, अर्थज्ञाने विषयः अर्थः इति। द्रव्यं गुणः कर्म सामान्यं विशेषः समवायः भावः इति सर्वेषामपि पदार्थानाम् एकैकः शब्दः अस्ति। द्रव्यस्य द्रव्यमिति, पृथिव्याः पृथ्वी इति, जलस्य जलमिति, एवं नाम वर्तते। तद्वारा तदेव ज्ञायते, किन्तु अन्यत् न ज्ञायते। पृथिवी इत्युक्ते जलं न ज्ञायते, जलम् इत्युक्ते पृथ्वी न ज्ञायते। अज्ञानी पुरुषः कदाचित् वदेत्, किन्तु एतत् शुद्ध अज्ञानिनां कृते न। किञ्चित् ज्ञानवतामेव शास्त्रे प्रवृत्तिः। तथा च ज्ञेयत्वं वाच्यत्वं पदार्थस्य लक्षणम्। एतद् लक्षणं किं करोति इत्युक्ते इतरभेदं साधयति इति वक्तव्यम्। किन्तु सप्तपदार्थाः एव सन्ति खलु, सप्तपदार्थभिन्नाः पदार्थाः न सन्ति, तथा च इतरभेदं न साधयति। एतद् लक्षणं ज्ञेयत्वं वाच्यत्वम् इत्येतद् लक्षणम् इतरभेदं न साधयति, अतः लक्षणं न भवति इति पूर्वपक्षः। तस्य समाधानमुच्यते
लक्षणस्य लक्षणं द्विविधम् एकम् इतरभेदसाधकत्वं यथा पृथिव्याः गन्धवत्वलक्षणं पृथिव्याः गन्धवत्वं पृथिव्याः इतर जलादि इतरभेदं निवारयति जलादि इतरभेद अभावं सूचयति जलादि इतरभेदं साधयति जलादि इतराणि न भवति जल पृथिवी इत्युक्ते जलादि इतरत् न कुतः गन्धवत्वात् गन्धवत्वम् अस्ति इति कृत्वा पृथिव्याः जलादि भेदः सिद्ध्यति एवं गन्धवत्वं यथा भवति तथा ज्ञेयत्वं वाच्यत्वमपि तथैव भवति इति वक्तव्यम् किन्तु ज्ञेयत्वं वाच्यत्वं तथा भवति वा ज्ञेयत्वं सप्तपदार्थेषु वर्तते वाच्यत्वं सर्वपदार्थेषु वर्तते तदितरदेव नास्ति तदितरभेदं न साधयति अतः वयं किं वदामः इत्युक्ते लक्ष्यवृत्तिधर्मः एव लक्षणं लक्ष्यवृत्तिधर्मत्वं लक्षणस्य लक्षणं तथा च ज्ञेयत्वं लक्ष्येषु पृथिव्या द्रव्यगुणकर्म सामान्यविशेषसमवायेषु अवश्यं तिष्ठति लक्ष्येषु अवश्यं भवति ज्ञेयत्वं वाच्यत्वम् इति तत्र समाधानम् उक्तम् पुनः अत्र एकः प्रश्नः किं सप्तैव पदार्थाः वदन्ति किमर्थं सप्तरेतरः पदार्थः नास्ति वा नास्ति इति सिद्धान्तः न अस्ति इति पूर्वपदार्थः कः पदार्थः अस्ति शक्तिः अपि च किं पदार्थः अस्ति सादृश्यं शक्तिः नाम किम् इति पुनः प्रश्नः शक्तिः नाम किम् इत्युक्ते कार्यकरणशक्तिः सर्वत्रापि शक्तिः भवत्येव तद् अग्निः अस्ति अग्नेः दाहकत्वशक्तिः जलस्य क्लेदकत्वशक्तिः जलं क्लेदकं क्लिन्नं करोति तथा च अग्निः ज्वलयति ज्वलनं करोति दाहकत्वशक्तिः अग्नौ वर्तते क्लेदकत्वशक्तिः जले अस्ति एवं भिन्नभिन्नशक्तयः भवन्ति अतः शक्तिपदार्थः अस्ति ज्ञायते यथा उदाहरणतया अग्नौ दाहकत्वशक्तिरस्ति मण्यादिप्रतिबन्धकम् अस्ति चेत् मणिः नाम चन्द्रकान्तमणि यदा अग्निर्भवति तदा अग्नौ हस्तं कुर्मः दहति किन्तु चन्द्रकान्तमणिरिति एकः मणिरस्ति तद् मणिं हस्ते धृत्वा हस्तम् अग्नौ स्थापयामः नैव दह्यते अग्निना हस्तः नैव दह्यते यतः तत्र चन्द्रकान्तमणिः वर्तते प्रतिबन्धकः तथा च किं भवति दाहकत्वशक्तिर्नश्यति यदा मणिः अपसार्यते मणिं वयम् अपनयामः तर्हि तत्र पुनः शक्तिर्जायते मणिः स्थाप्यते तर्हि दाहकत्वशक्तिर्नश्यति तथा च मण्यभावे शक्तिः उत्पद्यते मणिसत्त्वे शक्तिः नश्यति अतः शक्तिः उत्पद्यते नश्यति इति विषयः भवतु शक्तिः अङ्गीक्रियते
सः कुत्रचित् अन्तर्भावयितुं शक्यते खलु। द्रव्ये वा गुणे वा कर्मणि वा यत्र क्वापि अन्तर्भावयितुं शक्यते। गुणे अन्तर्भाव्यतां न, गुणेऽपि शक्तिरस्ति। यत् कारणं तत् शक्तिमत्, यत् कारणं तत् शक्तिमत्। यत्र यत्र कारणत्वं तत्र तत्र शक्तिमत्वं वर्तते। तथा च सर्वत्र अग्निः दहनकारणं, दहनरूपकार्यं प्रति अग्निः कारणं भवति। तथा च यत्र यत्र कारणत्वं तत्र तत्र शक्तिमत्वम् इति अवश्यं शक्तिः भवेदेव इति नियमः। तत्र पूर्वपक्षः क्रियते शक्तिः नास्ति, कारणत्वमेव धर्मः स्वरूपसम्बन्धेन भवति। कारणत्वं कारणं कारणत्वे भवति, कारणरूपमेव, स्वरूपसम्बन्धेन कारणत्वं भवति। तथा च शक्तिः वर्तते। शक्तिः कारणेषु सर्वत्रापि अस्ति, घटपटादौ अपि अस्ति। तथा च घटे जलानयनशक्तिरस्ति, घटे तण्डुलधारणशक्तिरस्ति, पटे मानरक्षणशक्तिरस्ति, पटे आच्छादकत्वशक्तिरस्ति। एवं सर्वत्र शक्तिरस्ति इत्युक्ते कारणत्वमस्ति इत्यर्थः। कारणत्वमेव शक्तिरिति वदामि। इत्युक्ते न तत् पृथगेव अङ्गीक्रियते इति मीमांसकाः वदन्ति। तर्हि प्रतिबन्धकमणिः अस्ति, तर्हि शक्तिः किमर्थं नश्यति इति वयं प्रश्नं कुर्मः। इदानीम् अग्नौ दाहनशक्तिरस्ति, किन्तु चन्द्रकान्तमणिम् आनीतवान् अहं। तथा च तत्र हस्ते हस्तस्य ज्वाला दहनं वा न भवत्येव, अतः कारणत्वमस्ति, शक्तिः न दृश्यते, शक्तिः नश्यति। किमर्थं नश्यति? यदि शक्तिः स्यात् तर्हि तिष्ठति, इत्युक्ते तथा न, शक्तिः उत्पद्यते नश्यति। प्रतिबन्धकमणिः आनीयते तर्हि, चन्द्रकान्तमणिरानीयते तर्हि शक्तिः नश्यति। किन्तु उत्तेजकमणिम् आनयामः, सूर्यकान्तमणिम् आनयामः तर्हि चन्द्रकान्तमणिसत्त्वेपि पुनः शक्तिर्जायते। अतः शक्तेः नित्यत्वं नास्ति, शक्तेः अनित्यत्वम्। एवं शक्तिः मणिरेव नास्ति इति मन्यताम्, तदा शक्तिः भवत्येव। मण्यादि अपसारणेनापि शक्तिर्नश्यति, अथवा उत्तेजकमणि दानं कुर्मः चेदपि शक्तिर्भवति। उत्तेजकमणिदानं कुर्मः प्रतिबन्धकमणिसत्त्वेपि, तदा शक्तिः पुनः जायते। अथवा प्रतिबन्धकमणिर्नास्ति तदा नश्यति। एतेन किं सिद्धं भवति इत्युक्ते, शक्तिः इति एकः पदार्थः, स च पदार्थः
ज्ञायते उच्यते इति कृत्वा पदार्थः। पदार्थः अङ्गीकृतः नाम किन्तु अतिरिक्तः पदार्थः किमर्थः इत्युक्ते विद्यमानेषु नान्तर्भवति शक्तिः। विद्यमानद्रव्ये नान्तर्भवति यतः गुणे अस्ति इति कृत्वा। वयम् उक्तवन्तः कारणमेव शक्तिधर्मः। शक्तिः कारणेषु भवति। यत्किञ्चित् वस्तु यस्य कस्यचित् कारणं भवत्येव। कस्यापि कारणं न भवति तर्हि ज्ञानस्यापि कारणं भवति। ज्ञानं प्रति विषयः कारणम् इति। यस्य ज्ञानं भवति तत्र तद्विषयः कारणं भवति। घटज्ञानम् आवश्यकं तर्हि घटः भवेत्। घटं विना घटज्ञानं कथं भवति? घटं विना घटज्ञानं कथं भवति? अतः घटः अस्ति चेदेव घटज्ञानं भवति। एवं रीत्या सर्वत्रापि ज्ञानस्य धर्मः विषयसत्त्वेव कार्यं भवति। अतः द्रव्यज्ञानं प्रति द्रव्यं कारणं भवति इति कृत्वा द्रव्यं शक्तिमत्। गुणज्ञानं प्रति गुणः कारणं भवति इति कृत्वा गुणः शक्तिमान्। कर्म ज्ञानं प्रति कर्म कारणं भवति इति कृत्वा कर्म शक्तिमत्। एवं सर्वपदार्थेषु अभावज्ञानं प्रति अभावः कारणम् इति कृत्वा अभावः शक्तिमान्। समवायज्ञानं प्रति समवायः कारणम् इति कृत्वा समवायः अपि शक्तिमान्। एवं सर्वत्र शक्तिमत्वम् अस्त्येव। अतः गुणे अस्ति इति कृत्वा द्रव्ये नान्तर्भवति। एकः नियमः अस्ति। गुणे अस्ति तर्हि गुणः न भवति। गुणे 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 अस्ति तर्हि तद्द्रव्यं न भवति। यतः द्रव्ये गुणः भवति किन्तु गुणे द्रव्यं न भवति। द्रव्ये गुणः भवति किन्तु गुणे द्रव्यं न भवति। गुणे गुणः न भवति। गुणः द्रव्ये एव भवति। कर्म गुणे न भवति। तथा च शक्तिः न द्रव्यधर्मः न गुणधर्मः। शक्तिः न द्रव्यं न गुणः न कर्म। द्रव्यगुणकर्माणि त्रीण्यपि न भवति शक्तिः। कुतः? गुणवृत्तित्वात्। गुणे द्रव्यं न भवति, गुणो न भवति, कर्म न भवति। तर्हि जातिर्भवतु शक्तिः न। शक्तिः अनित्यः, अनित्यपदार्थः। यदा ज्ञानं भवति तदा तत्र कारणं भवति। यदा ज्ञानं न भवति तदा तस्य वस्तुनः कारणत्वं नास्ति। अतः शक्तिर्नास्ति। यत्किञ्चित् कार्यदशायामेव कारणे शक्तिर्भवति। कार्यं नास्ति, कारणं नास्ति, शक्तिर्नास्ति इति वक्तव्यम्। इत्युक्ते कार्यदशायामेव वक्तव्यम्। अतः एकैकवारं शक्तिर्भवति, एकैकवारं शक्तिर्न भवति। अतः शक्तिः अनित्यः पदार्थः। अतः जातिः विशेषः समवायः एते नित्यपदार्थाः। जातिः घटत्वं पटत्वं कुड्यत्वम् इत्यादि जातिः नित्यपदार्थः। शक्तिस्तु अनित्यपदार्थः। अतः शक्तिः न जातिः।
अनित्यत्वात्, शक्तिः न विशेषः अनित्यत्वात्। विशेषः नित्यपदार्थः, नित्यद्रव्येषु नित्यं व्यक्तिगतो धर्मः एव विशेषपदार्थः। तथा च न भवति विशेषः। शक्तिः समवायः न भवति, शक्तिः सम्बन्धः न। शक्तिः एकः धर्मरूपः, जातिवत् विशेषवत् गुणवत् कर्मवत् एकः पदार्थः, न तु सम्बन्धः। अतः भावत्वात् न अभावः। अभावः इति वक्तुं न शक्यते शक्तिः, यतः अभावः न, शक्तिः न अभावः, शक्तिः भावः। तथा च अनित्यत्वे सति, गुणवृत्तित्वे सति, भावत्वे सति असम्बन्धत्वं शक्तेः लक्षणम्। अतः विद्यमानेषु न अन्तर्भवति, विद्यमानेषु सप्तसु पदार्थेषु न अन्तर्भवति, अतिरिक्तश्च भवति। अतः शक्तिः अष्टमः पदार्थ, सप्तमः अष्टमः पदार्थः इति निरूपणम्। एतावत्पर्यन्तः पाठः ज्ञातो वा सन्देहाः सन्ति वा? सम्यक् अवगतं वा असम्यक् अवगतं वा, न ज्ञातं वा, केवलं गानवदस्ति वा? मध्ये प्रश्नाः कर्तव्याः, न क्रियन्ते तर्हि ज्ञायते वा न ज्ञायते। कथमस्ति पृच्छन्तु, वदन्तु। मध्ये प्रष्टुं शक्यते, मध्ये ऊ ऊ ऊ इति वा वक्तव्यम्। वदामि महोदय, परन्तु सम्यक् एव अवगतं महोदय। एतावत्पर्यन्तं पुनः भवान् उक्तवान् अद्यापि, अतः सम्यक् एव अवगतम्। सन्देहाः भवेयुः, सन्देहाः भवन्ति चेदेव कथनसमये एव सन्देहः भवेयुः। तदा शृण्वन्ति वा न वा इति सन्देहः मम भवति। भवतां सन्देहः नास्ति चेत् मम सन्देहः भवति। महोदय, अत्र शक्तिः अनित्या इति तस्य पदार्थत्वं नास्ति। अनित्यपदार्थः कुतः इति पृच्छति वा? आम् आम् महोदय। जायते नश्यति इति उक्तं खलु वत्से? आम् आम्। प्रतिबदाहे अग्नौ शक्तिरस्ति, सा शक्तिः मणि आनयनेन नश्यति, पुनः मणि अपसारणेन शक्तिः जायते। अतः जायते म्रियते इतिवत् अनित्यत्वं वर्तते शक्तेः। आम्, तस्य अनित्यत्वम् अस्ति इति पदार्थत्वं नास्ति इति उक्तं। पदार्थत्वं नास्ति वा? शक्तिः अस्ति, अनित्यपदार्थः इति। अनित्यः इति कृत्वा जातिर्न भवति, अनित्यः इति कृत्वा विशेषो न भवति, समवायः। जातिः विशेषः समवायाः नित्याः वत्से। अतः शक्तिर्जातिरेव भवतु, शक्तिः नाम धर्मः, शक्तिर्जातिरेव भवतु इति कश्चन उक्तवान्। न इति समाधानम्। कुतः शक्तिः जायते, नित्यः न, जातिस्तु नित्या। अतः जाति भिन्ना शक्तिः, विशेष भिन्ना शक्तिः। कुतः विशेषः अपि नित्यद्रव्यवृत्तिः, व्यक्तिगतः नित्यः धर्मः। शक्तिः नित्यधर्मः इति वक्तुं न शक्यते। यदा वयं कारणत्वं स्वीकुर्मः तदा तत्र शक्तिः जायते, नो चेत् न। इदानीं मृत्तिका अस्ति, मृत्तिकायां शक्तिः अस्ति इत्यत्र कदा ज्ञायते? सामान्यपृथिव्यां कथं घटः भवति? कुलालः भवेत्, सः घटं निर्मातुम् इच्छेत्,
तदा तस्य मृत्तिकायाः घटनिर्माण समये उपयोगित्वरूपशक्तिर्भवति। आम्। नो चेत् न ज्ञायते। अवगतं वा न वा? अत्र शक्तिः पदार्थः एव इति वा? सः शक्तिः पदार्थः अतिरिक्तः पदार्थः इत्यपि वदति उभयं। पदार्थः कथं ज्ञायते उच्यते इति कृत्वा पदार्थः पर्याप्तं आम् तदेव आम् आम् पदार्थः। किन्तु इतरेषु न अन्तर्भवेत्। एकं पदार्थं नूतनपदार्थं कदा अङ्गीकुर्मः? सः विद्यमानेषु नास्ति चेत् अङ्गीकुर्मः। इदानीं वयं त्रयः श्रोतारः, श्रोतारः चेत् चतुर्थः अपि अस्ति श्रोता पार्थसारथिः इति वयं वदामः। यदि चतुर्थः अपि पार्थसारथिः श्रोता अस्ति चेत् दृश्येत, न दृश्यते अतः नास्ति। भवन्तौ द्वौ दृष्टौ, यदि सोऽपि स्यात् तर्हि सोऽपि दृश्येत खलु। यदि मृत्तिकायां कारणत्वम् अस्ति इत्यत्र निरूपणमेकं साधनं भवेत्। घटं करोति वा किं करोति इति निर्णयं करोतु। यदि घटं करोति तर्हि मृत्तिकाम् आनयतु। सम्यक् मृत्तिका आनेतव्या। ज्ञातम्? सम्यक् मृत्तिका आनीयते तर्हि घटः भवति। अतः तदा एव ज्ञायते मृत्तिका घटकरणसमये एव तस्य शक्तिरस्ति इति ज्ञायते। नो चेत् अन्यत्र घटं न कुर्मः, किमपि न कुर्मः, सुष्ठु वयं स्वपिमः, भूमिरपि तत्रैव अस्ति। कस्य कारणम्? अथवा किं वक्तव्यं, निद्रां कर्तुं भूमिः कारणम् इति वक्तव्यम्। तदानीम् अस्माकं निद्रायाः कृते साधनं भवति, तत्र शक्तिरस्ति। निद्रा अस्मान् स्वापयति भूमिः, आधारः। आधाररूपकारणत्वेन भूमिः अस्माकं रक्षणं करोति। नो चेत् पतामः, कुत्र पतामः न ज्ञायते। कियत्पर्यन्तं गच्छामः, कुत्र गच्छामः न ज्ञायते, यदि आधारः नास्ति। अतः भूमिः आधारः अस्ति इति कृत्वा आधाररूपस्य भूमेः ग्रहणरूपशक्तिः आधाररूपे रूपभूमेः कारणत्वं न ज्ञायते, शक्तिः अपि न ज्ञायते। किमपि कार्यं सूचयामः तर्हि एव शक्तिः ज्ञायते, नो चेत् न। अतः शक्तिः अनित्याः। अतः इतरेषु सप्तपदार्थेषु भिन्नः इति वा? शब्द पदार्थात् अस्ति किन्तु नित्यः न भवति। यदा ज्ञानं वा तद्वारा किमपि कार्यं वा भवति चेत् ज्ञायते। यदा ज्ञायते तदा अस्ति, यदा न ज्ञायते तदा नास्ति। तदा नास्ति। अतः शक्तिः अनित्यपदार्थः, अष्टमपदार्थः। मम पार्श्वे अष्टमपदार्थः अष्टमपदार्थ एव। अष्टमपदार्थ इति कथं वदामः? सप्तसु नान्तर्भवति इति कृत्वा। कथं नान्तर्भवति इत्युक्ते अनित्यत्वात् नान्तर्भवति, गुणवृत्तित्वात् नान्तर्भवति। गुणवृत्तित्वात् किमर्थं नान्तर्भवति? गुणे गुण अनङ्गीकारः। गुणे द्रव्यमपि न भवति, गुणे कर्मापि न भवति। इदानीं रूपमस्ति, रूपे घटः भवति वा घटे रूपं भवति? घटे रूपः भवति।
घटे रूपः भवति घटे रूपं भवति, रूपे घटः न भवति खलु। न भवति न भवति न भवति। गुणे रसः भवति वा? न भवति गन्धे रसः भवति वा? रसे गन्धः भवति वा? न भवति गन्धोऽपि रसोऽपि फले भवति। गन्धोऽपि रसोऽपि फले भवति, किन्तु गुणे गुणे गुण गुण गुणं न गुणः न भवति इति। गुणे गुणः न भवति इति, किन्तु शक्तिः गुणे भवति, अतः एषः गुणः न। कथं शक्तिर्गुणः भवति? गुणे भवति इत्युक्ते गुणः अपि कारणं खलु कस्यचित्। शक्तेः आमां यत् कारणं भवति तत् शक्तिमान् भवति, तत् शक्तिमत् भवति। गुणज्ञाने गुणः कारणं, संयोगः कारणं, कपालद्वय संयोगः घटं प्रति कारणम्। अतः संयोगे शक्तिरस्ति, घटजनन शक्तिरस्ति। कपालद्वय संयोगे घटजनन शक्तिरस्ति। अतः प्रश्नाः कर्तव्याः सम्यक् अवगमनार्थं। तत्र द्वयस्य शक्तिरस्ति घटनिर्माणार्थं। कपालद्वयम् आवश्यकं खलु। कपालद्वयं भग्नं चेत् शक्ति अपि नश्यति। शक्तिः घटनिर्माणशक्तिः नश्यति। निर्माणशक्तिः न, घट एव नश्यति। न घट एव नश्यति। कपालद्वयं भग्नमिति वदति खलु भवान्। कपालद्वयं कारणमिति वदतु। कपालद्वय कारणशक्तिः। कपालद्वयं कारणमिति कृत्वा कपालद्वये शक्तिरस्ति। अहं गच्छामि इति कृत्वा मम पादे शक्तिरस्ति। अहं भोजनं करोमि इति कृत्वा भोजनक्रियां दर्शयित्वा मम शक्तिरस्ति इति वदामि। ततः शत्रुं स्थापयित्वा अहं युद्धं कर्तुं शक्नोमि इति शक्तिं दर्शयामि। युद्धे कोऽपि पुरतः नास्ति, अहं शक्तिमान् शक्तिमान् इति किं साधयामः? अतः कदा ज्ञायते इत्युक्ते कार्यवेलायामेव ज्ञायते। कार्यवेलायां ज्ञायते इति कृत्वा कार्यस्य कार्ये शक्तिः अपि एकः अङ्गः भवेत् खलु महोदय। कार्ये शक्तिरपि अङ्गः न, यत् कारणं तत्र शक्तिरस्ति इति वदामः वयं। दाहः भवति, सर्वाः गच्छन्ति वा? सर्वाः आहूयन्तां, यथापि बहवः आगताः सर्वानपि आह्वयन्तु। अनन्तरं 10 निमेषाः भाषणं कृत्वा प्रेषयन्तु। अनागतान् सर्वान् आह्वयन्तु। भवती सर्वान् उक्त्वा आगच्छतु वत्से। अन्यान् अत्रत्यान् तत्रत्यान् सर्वान् आह्वयन्तु। अतः शक्तिः सर्वत्रापि अस्ति। शक्ति सर्वत्र अस्ति किन्तु सर्वदा नास्ति इति अतिरिक्तपदार्थः। सर्वदा नास्ति इति कृत्वा न गच्छन्तु। अन्यान् सर्वान् आह्वयन्तु।
अत्रत्यानपि आह्वयतु। केऽपि न सन्ति वा? अतः शक्तिः सर्वत्र अस्ति। शक्ति कारणेषु शक्तिः अस्ति, सर्वदा न भवति। यदा कार्यं भवति तदा शक्तिः ज्ञायते। ज्ञायते इति कृत्वा शक्तिः पदार्थः इति ज्ञायते। तथा च गुणे अस्ति इति कृत्वा गुणे द्रव्यं न भवति, गुणे गुणः न भवति, गुणे कर्म न भवति, चलने रूपं न भवति। चलनमपि घटे भवति, रूपमपि घटे भवति, किन्तु चलने रूपं, रूपे चलनमपि न भवति। अतः गुणे अस्ति इति कृत्वा द्रव्यं न भवति, गुणः न भवति, कर्म न भवति, शक्तिः। अतः एतेभ्यः पृथक्। अनित्यः इति कृत्वा जातिर्न भवति, विशेषः न भवति, समवायः न भवति। एवं भावः भावत्वेन ज्ञायते इति कृत्वा अभावः न भवति। शक्ति अस्ति अस्ति इति उच्यते शक्ति। एवं महोदय तस्य प्रागभावः न भवति वा? प्रागभावः न भवति वा? तस्य उत्पत्तिः प्रागभावः भवति, प्रागभाव एव न भवति। कस्य प्रागभावः भवति? शक्तेः प्रागभावः भवति, किन्तु शक्तिरेव प्रागभावः न। इदानीं घटस्य प्रागभावः भवति, घट एव प्रागभावः वा? न, घटस्य अनुत्पत्तिर्भवति, किन्तु घट एव अनुत्पत्तिर्वा? न भवति। एवं प्रध्वंसः न भवति। शक्तेः ध्वंसः भवति, किन्तु शक्तिरेव ध्वंसः न भवति। भावः शक्तिः। महोदय तर्कसंग्रहे तु सप्तपदार्थाः उच्यन्ते खलु? तर्कसंग्रहे पदार्थाः उक्ताः खलु? अत्र शक्तिः इति इतोपि एका अन्या आगता। अधिकतया पूर्वपक्षी उक्तवान्, एतावता सिद्धान्ती नोक्तवान्। सिद्धान्ती किम् उक्तवान् इति वयं श्वः चिन्तयामः। एतावत्पर्यन्तं शक्तिविषये इतोपि किञ्चित् यत् ज्ञातं 10 वाक्यानि लिखन्तु। आं महोदय, लिखामि। अस्तु महोदय। रिकार्डिंग सर्वे सन्तु, सर्वे भद्राणि पश्यन्तु।